रेम गणपतये गणपत नम वरभरदर्वजनमेव नय स्वाहा ओं मई ह्रीं श्री श्रीमात्रेय नम शिवचितई गुरी ओम नम शिवाय ओम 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 श्री गुरभ्यो नमगलचल्लेणुगोपालदत्तात्रेय स्वामी नम ओम श्रां ओं झम ई ओम श्रा धूम त्रम ओम नमः शिवाय वेण दत्तात्रेय नम ओं मई द्रौपुरीं वेणु दत्लक्ष्मीदेव्य नमः ॐ ह्रीं रौं ह्रीं रौं विष्णुजगतये नमः ॐ श्रीं रौं रामाय न ॐ श्रीं श्रियै नमः ॐ कमलालमेरुचक्रमा नमः ह्रीं मात्रे नम ॐ नमः शिवाय ॐ श्रीकृष्णाय न ॐ क्लीं कृष्णाय नमः श्रीकृष्णभुजङ्गप्रयातास्तकम् सदा गोपि कर्मण्डले राजमानं लसनृत्यबन्धादिलीलानिदानं जलदर्पकन्दपशोभाभिदानं भजे नन्दसूनं सदानन्दरूपम् व्रजस्त्रीजनानन्दसन्दोहसक्तं सुधावर्षिवं सीनिनादानुरक्तं त्रिभङ्गाकृते श्रीकृतश्रेयभक्तं भजे नन्दसूनुं सदानन्दरूपम् पुरद्रासलीलाविलासातिरम्यं परित्यक्तगेहादिदासैकगम्यं विमानस्थिताशेषदेवादिदन् देवादिनम्यम् ஜே நந்தசூம் சதனந்தம் லீலாரசுதமஸ்வீகண்டைக்கலம் ராத்மாவோதம் திரிபங்கம் பஜே நந்தசூனு சதானந்தம் ரசமோதம்பீரீகராசம்

कृतश्रीय गोपीमनोवृत्तिपालं कृतानन्द चौचादिलीलारसालौ भजे नन्द सूनुं सदानन्दरूपं कृताद्रीश गोवर्धनाधारगस्तं परित्रात गो गोपगोपी समस्तं सुराधीश सर्वादिदेव प्रशस्तं भजे नन्द सदानन्दरूपम् इति श्रीहरिरायाचार्यविरचितम् श्रीभुजङ्गप्रयातास्तकं सम्पूर्णम् ॐ श्रीकृष्णाय नमः ॐ श्रीकृष्णाय नमः श्रीपराङ्कुशास्तकं त्रैविध्यवृद्धजनमूर्तविभुविभूषणं भीवु यत् सम्पच्च सात्विकजलस्य यदेव नित्यम्

यन् मण्डलम श्रुतिगतं प्रडवन्ति विप्राः तस्मै नमो वकुलभूतन भस्కరाय पत्यश्रेय प्रसादेन प्राप्त सार्वज्ञ संपदं प्रपन्न जनकूटस्तं प्रपद्ये श्री परांकुशं षटकोपमुनिं वन्दे षटानां बुद्धे दूषकं अज्ञानां ज्ञानजनकं पिंटृणी मूल संत्रयम् वकुलाभरणं वन्दे जगदाभरणं मुनिं यः श्रुतेरुत्तरं भागं चक्रे द्राविडभाषया नमज्जन नमजनस्य चित्तभक्ति भक्तिचित्रतूलिका नमजनस्य चित्तभक्ति भक्तिचित्रतूलिका ववाहि भैरव वीर्यभञ्जनेन नरेन्द्र मंत्रयन्त्रण प्रपन्न लोक कैरव प्रसन्न चारु चंद्रिका षटारीहस्त मुद्रिका हटाद्दुनो तुमे तमहा बहुलालं कृदं श्रीमच्छतकोप पदद्वयम् अस्मत्कुलधन भोग्यमस्तु मे मूर्धिभूषण भट्टा भट्टराचार्यतपरांकुशास्तक संपूर्ण श्री गोविंदाष्टक ॐ कृष्णाय नमः ॐ गोविन्दाय नमः सत्यं ज्ञानमनातं नित्यमनाकाशं परमाकाशं वोसप्राङ्गणरिङ्खणलोलम् अनायासं परमायासं मायाकल्पितनाना గోవిందరమానందం సాదనాదం ప్రణమత గోవిందం పరమానందం మృత్మేతిశోదాడన శైశవస్రావక్తోకార్దశలకాలు लोकत्रयपुरमूलस्तम्भं लोकालोकमनालोकं लोकेशं परमेशं प्रणमत गोविन्दं परमानन्दम् त्रैवेष्टपरि त्रैवेष्टपरिपु परिपु त्रैविष्टपरिपुवीरघ्रं त्रै क्षितिभारग्रं भवरोगघ्नं कैवल्यं नवनीताहारम् अनाहारं भुवनाहारं वैमल्यस्फुटचेतो वृत्तिनिशेषाभासमानाभासं करिशैवं केवलशान्तं प्रणमत गोविन्दं परमानन्दम् गोपालं गोपालं कुलगोपालम् गोपी खेलन गोपीखेलन गोवर्धनधृतिलीलालितगोपालं गोविन्निगदित गोविन्द स्फुटनामानं बहुनामानं गोचर गोचरदूरं प्रणमत गोविन्दं गो गो भेदं भेदावस्तम भेदावस्तमभेदाभम् शश्वद्गोकुरनिर्धूतोगतविगुणीधूसरसौभाग्यम् श्रद्धाभक्तिगृहीतानन्दमचिन्त्यं चितिचिन्तितसद्भावं चिन्तामणिमहिमानं प्रणमतगोविन्दं परमानन्दम् स्थानव्याकुलयोषिद्वस्त्रमुपादायागमुपारूढम्

कान्तं कारणकारणमादिमनादिं कालघनाभासं कालिन्दीगतकालियर कालियशिरसीषुरुत्यन्तरमुहुरत्यन्तं कालं कालकलातीतं कलिताशेषं कलिशदोषग्रं कालत्र जगतिहेतुं प्रणमतं गोविन्दं परमानन्दम् भुवि गण वन्द्यायां तु वृन्दावनभुवि बृन्दारकगणवृन्दाराधितवन्द्यायां वृन्दाभामलमन्दस्मेरसुदानन्दं सुमहानन्दं वन्द्यादेशमहामुनिमानसवन्द्यानन्दपदद्वन्द्वं गुणाब्धिं प्रणमत गोविन्दं परमानन्दम् गोविन्दाष्टकमेतदधीते गोविन्दपितचेतायो गोविन्दच्युतमाधवविष्णो गोकुलनायककृष्णेति गोविन्दग्निसरोजध्यानसुधा जलधौ तमस्त भो गोविन्दं परमानन्दं अमृतमन्तस्तम शतम् भिती इति श्रीमत् परभूंस परिव्राजताचार्यस्य निगोविन्द भगवत पूज्यपाद शिष्यस्य श्री मदचन्कर भगवतः कृतो श्री गोविन्दाष्टकं सम्पूर्णं लोकाजमत्तासुकिनो भवन्तु लोकासमस्तासुकिनो भवन्तु लोकासमस्तासुकिनो ओम शाँ ते शां स्वस्ति